ओम श्रीं ह्रीं क्लीं ग्लौं गं गणपतये नमः वरवरद सर्वजनन्ये वशमानय स्वाहा। ओम ऐं ह्रीं श्रीं श्रीमात्रे नमः शिवशक्त्यैकरूपिण्ये नमो नमः शिवाय। ओम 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 श्री गुरुभ्यो नमः। मुगिलचल्ल वेणुगोपाल दत्तात्रेय नमः। ओम राम दत्तात्रेय नमः। ओम श्री गुरुभ्यो नमः। सुखाष्टकम् भेदाभेदौ सपदि गलितो पुण्यपापे विशीर्णे मायामोहौ क्षयमधिगतो नष्टसन्देहवृत्ते शब्दातीतं त्रिगुणरहितं प्राप्य तत्त्वावबोधम् नित्रैगुण्ये पदि विचरतां कोविदेको निषेधः। यस्तात्मानं सकलवपुषामेकमन्तर्बहिस्थं दृष्ट्वा पूर्णं खमिव सततं सर्वभाण्डस्तमेकं नान्यत् कार्यं किमपि च तथा कारणात् भिन्नरूपम् निस्त्रैगुण्ये पथि विचरतां को विधि को निषेधः। यद्वर्णध्योऽम्बुधिमधिगतात् सागरत्वं प्रपन्नाः तद्वज्जीवाः समरसगतातिस्वरूपं प्रपन्नाः वाचातीते समरसगणे सच्चिदानन्दरूपे निस्त्रैगुण्ये पथि विचरतां को विधि को निषेधः। हेम्नः कार्यम् उत वः गतं हेमतामेति तद्वत् क्षीरं क्षीरे समरसगतं तोयमेवाम्बुमध्ये एवं सर्वं समरसगतं त्वं पदं तत्पदार्धे निस्त्रैगुण्ये पथि विचरतां को विधि को निषेधः। कश्चात्राहं किमपि च भवान् कोऽयमत्र प्रपञ्चः स्वान्तर्वेद्ये गगनसदृशे पूर्णतत्त्वप्रकाशे आनन्दाख्ये समरसघने बाह्यगन्तर्विलीने निस्त्रैगुण्ये पथि विचरतां को विधि को निषेधः। दृष्ट्वा सर्वं परमममृतं स्वप्रकाशस्वरूपं बुद्ध्वात्मानं विमलमचलं सच्चिदानन्दरूपं ब्रह्माधारं सकलजगतां साक्षिणं निर्विशेषं निस्त्रैगुण्ये पथि विचरतां को विधि को निषेधः। कार्याकार्यं किमपि चरतो नैव कर्तृत्वमस्ति जीवन्मुक्तिस्थितिरिह गता दग्धवस्त्रावभासा एवं देहे प्रचलिततया दृश्यमानः समुक्तो निस्त्रैगुण्ये पथि विचरतां को विधि को निषेधः। यस्मिन् विश्वं सकलभुवनं सैन्धवं सिन्धुमध्ये हृद्यं भग्निं वग्निश्वसनगगनं जीवभावक्रमेण यज्जल्लेनं तदिदमखिलं सच्चिदानन्दरूपं निस्त्रैगुण्ये पदि विचरतां को विधि को निषेधः। सत्यं सत्यं परमममृतं शान्ति कल्याणहेतुं मायारण्ये दहनममलं शान्तिनिर्वाणदीपं तेजोराशिं निगमसदनं व्यासपुत्राष्टकं यः प्रातःकाले पठति साहससहसा याति निर्वाणमार्गम् इति सुखाष्टकं सम्पूर्णम्। ओम श्री याज्ञवल्क अष्टोत्तरशतनाम स्तोत्रम् अद्य करिष्ये नमः। ओम अस्य श्री याज्ञवल्क अष्टोत्तरशतनाम स्तोत्रस्य
कात्यायन ऋषिः अनुष्टुप्छन्दः श्री याज्ञवल्को गुरुः श्रौं बीजं ह्रीं शक्तिः ह्रूं कीलकं मम श्री याज्ञवल्क्यस्य प्रसादसिद्ध्यर्थे जपे विनियोगः ह्रौं अङ्गुष्ठाभ्यां नमः ह्रीं तर्जनेभ्यां नमः ह्रूं मध्यमाभ्यां नमः ह्रैं अनामिकाभ्यां नमः ह्रौं कनिष्ठिकाभ्यां नमः अहः करतलकरपृष्ठाभ्यां नमः ह्रां हृदयाय नमः ह्रीं शिरसे स्वाहा ह्रूं शिरसाय शिखायै वषट् ह्रैं कवचाय हुं ह्रौं नेत्रत्रयाय वौषट् रघकास्त्राय फट् भूर्भुवस्वरोमिति दिग्बन्धः ध्यानं वन्देऽहं मङ्गलात्मानं भान्वं भास्वन्तं वेदविग्रहं याज्ञवल्क्यं मुनिश्रेष्ठं जिष्णुं हरिहरप्रभुं विद्युतेन्द्रियं जितक्रोधं सदा ध्यानपरायणम् आनन्दनिलयं वन्दे योगानन्दं मुनीश्वरम् वेदान्तवेद्यं सकलागमग्नं दया सुधा सिन्धुमनन्तरूपं याज्ञवल्क्यं परिपूर्णचन्द्रं श्रीमद्गुरुं नित्यमहं नमामि प्राणमाद्यं दिनमणिं योगीश्वरशिरोमणिम् अर्वज्ञं याज्ञवल्क्यं तद्शिष्यं कात्यायनं मुनिं पञ्चपूजा लं पृथिव्यात्मने गन्धान् धारयामि हम आकाशात्मने पुष्पाणि समर्पयामि यं वायुवात्मने धूपमाग्रापयामि रं वक्ण्यात्मने दीपं दर्शयामि वं अमृतात्मने दिव्यामृतं महानैवेद्यं निवेदयामि सं सर्वात्मने समस्तराजोपचारां देवोपचारां समर्पयामि मुनयः ऊचुः भगवन्मुनिशार्दूल गौतम ब्रह्मवित्तमः उपायं कृपया ब्रूहि तत्त्वज्ञानस्य नो दृढं कृतप्रश्नेषु तेष्वेवं कृपया मुनिसत्तमः ज्ञात्वा मुहूर्तं धर्मात्मा इदं प्राह स गौतमः गौतम उवाच उपाय श्रूयतां सम्यक् तत्त्वज्ञानस्य सिद्धये यथामति प्रवक्ष्यामि विचार्य मनसा मुहुः शृणुध्वं मुनयो यूयं तत्त्वज्ञानं बुभुत्सवः यस्य स्मरणमात्रेण सुलभस्तत्त्वनिश्चयः ब्रह्मिष्ठ प्रवरस्यास्य याज्ञवल्क्यस्य शोभनं नाम्नामष्टोत्तरं शतं तत्त्वज्ञानप्रदायकं सर्वपापप्रशमनं चायुरारोग्यवर्धनम् अष्टोत्तरशतस्यास्यानुषिः कात्यायन स्मृतः चन्दोऽनुष्टुप्देवता च याज्ञवल्को महामुनिः इदं जपन्ति ये वैते मुक्तिमेव वसमाप्नुयुः स्तोत्रम् श्रीयाज्ञवल्क्यो ब्रह्मिष्ठो जनकस्य गुरुस्तदा लोकाचार्यस्तदा ब्रह्मा मनोजो योगिनां पतिः शाकल्य प्राणदाता च मैत्रेयी ज्ञानदो महान् कात्यायनी प्रियशान्तः शरणात्राणतत्परः कर्मशास्त्रप्रणेता च ब्रह्मविद् ब्रह्मणोत्तमः योगीश्वरो योगमूर्तिः योगशास्त्रप्रवर्तकः गतागतज्ञो भूतानां विद्या विभागवत् भगवान् शास्त्रतत्त्वज्ञां तपस्वी शरणं विभुः तत्त्वज्ञानप्रदाता च अर्वज्ञः करुणात्मवान् संन्यासिनामादिमश्च सूर्यशिष्यो जितेन्द्रियः अयातयाम संज्ञायां प्रवर्तनपरो गुरुः वाजिविप्रोत्तमः सत्यः सत्यवादी दृढव्रतः रात्रिप्रसादसंलब्ध गायत्री महिमामतिः राज्यस्तुतो धर्मपुत्र यागाद्वर्योर्विचक्षणः दुष्टराज्ञां शापदाता दुष्टानुग्रहकारकः अनन्तगुणरत्नाढ्यो भवसागरतारकः मतिमात्रात् पापहन्ता
ज्योतिर्ज्योतिर्विदाम्बरः विश्वाचार्यो विष्णुरूपो विश्वप्रियहिते रतः श्रुतिप्रसिद्धसिद्धात्मा समचित्तः कलाधरः आदित्यरूप आदित्य सहिष्णुर्मुनिसत्तवः सामश्रवादिशिष्यैश्च पूजताङ्घ्रिदयानिधिः ब्रह्मरातसुतश्रीवान् पङ्क्तिपावनपावनः संशयस्यापि सर्वस्य निवर्तनवटुव्रतः कनकादिमहायोगी पूजितः पुण्यकृत्तमः सूर्यावतार शुद्धात्मा यज्ञनारायणं सभृत् आदिवैदेहशालाङ्का ऋषिजेतात्रयीमयः होताश्वलमुनिप्राप्त प्रभावकार्यसाधकः शरणागतवैदेहः कृपालुलोकपावनः ब्रह्मष्टप्रवरोदान्तो वेदवेद्यो महामुनिः वाजीवाजसैनेयश्च वाजिविप्रकृताधिकृत् कल्याणदो यज्ञराशि यज्ञात्वा यज्ञोत्पत्तलः यज्ञप्रधानो यज्ञेश प्रीतिसञ्जनो ध्रुवः कृष्णद्वैपायनाचार्यो ब्रह्मदत्तप्रसादकः शाण्डिल्यविद्याप्रभृति विद्यावादेषु निष्ठितः अज्ञानान्धतमः सूर्यो भगवद्ध्यानपूजितः त्रयीमयो गवां नेता जयशैलप्रभाकरः ऐशम्पायनशिष्याणां तैत्तरीयत्वदायकः अन्वादिभ्यो यातयाम शाखाध्यापयितृत्वभाक् पङ्क्तिपावनविप्रेभ्यः परमात्मैकबुद्धिमान् तेजोराशिपिशङ्गाक्षः परिव्राजकरान्मुनिः नित्यानित्यविभागज्ञः सत्यासत्यविभागवित् फलश्रुति एतदष्टोत्तरं शतं नाम्नां गुह्यतमं विदुः याज्ञवल्क्यप्रसादेन ज्ञात्वोक्तं भवतां मयं जपध्वं मुनि शार्दूला तत्त्वज्ञानं दृढं भवेत् प्रातःकाले समुत्थाय स्नात्वा नियतमानसः इदं जपति योगीशानां नामस्तोत्तरं शतं स एव मुनिशार्दूलो दृढतत्त्वधियाम्बरः विद्यार्थी चाप्नुयात् विद्यां धनार्थी चाप्नुयात् धनम् आयुरर्थी च दीर्घायुः नापमृत्युर्न वाप्नुयात् राजार्थी राज्यभूयात् कन्यार्थी कन्यकां लभेत् रोगतो मुच्यते रोगात् त्रिंशद्वारं जपेन्नरः शतवारं भानुवारे जप्त्वा अभीष्टमवाप्नुयात् इत्युक्तं समुपाश्रित्य गौतमेन महात्मना तदैव जपुस्तत्र ते सर्वेऽपि अपि जदाक्रमं ब्राह्मणान् भोजयामासुः पुनश्चरणकर्मणि अष्टोत्तरशतस्यास्य यज्ञवल्क्यस्य धीमतः अत्यन्तगूढमाहात्म्यं भस्मच्छन्मानलोपमम् ततस्तु ब्रह्मविद्येष्टो गौतमो मुनिसत्तमः प्राणायामपरो भूत्वा स्नात्वा तद्ध्यानमस्थितः रामङ्गुष्ठाभ्यां नमः गिरिं तर्जनीभ्यां नमः हुरुं मध्यमाभ्यां नमः हैरायीं कानामिकाभ्यां नमः ह्रौं कनिष्ठिकाभ्यां नमः ह्रः करतलकरपुष्टाभ्यां नमः ह्रौं हृदयाय नमः ह्रीं शिरसे स्वाहा ह्रौं शिखायै वषट् ह्रायीं कवचाय हुं ह्रौं नेत्रत्रयाय वषट् ग्रहः अस्त्राय फट् भूर्भुवस्वरोमिति दिग्विमोकः इति श्रीमदादित्यपुराणे सनत्कुमारसंहितायां गौतममुनिवृन्दासंवादे श्रीयाज्ञवल्क्यस्याष्टोत्तरशतनामस्तोत्रं सम्पूर्णम्। ॐ योगेश्वराय विद्महे याज्ञवल्काय धीमहि तन्नः शुक्लप्रचोदयात्। ॐ योगेश्वराय विद्महे याज्ञवल्काय धीमहि तन्नः शुक्लप्रचोदयात्। ॐ योगेश्वराय विद्महे याज्ञवल्काय धीमहि तन्नः शुक्लप्रचोदयात्। ॐ याज्ञवल्क्यस्तोत्रं सम्पूर्णम्। ॐ श्रीगुरुभ्यो नमः। ॐ श्रीगुरुभ्यो नमः। श्री विद्यारण्यस्तोत्रशतनामस्तोत्रम्। विद्यारण्य महायोगी महा
प्रकाशकः श्रीविद्यानगरो दत्ता विद्यारत्नमहोदधिः रामायण महासप्ता कोटिमन्त्रप्रकाशकः श्रीदेवी करुणापूर्णः परिपूर्णमनोरथः विरूपाक्ष महाक्षेत्र स्वर्णवृष्टिप्रकल्पकः वेदत्रयोल्लसद्भाष्य कर्ता तत्त्वार्थकोविदः भगवत्पादनिर्णेता सिद्धान्तस्थापनप्रभुः वर्णाश्रमव्यवस्थाता निगमागमसारवित् श्रीमत्कर्नाटकराजराज्य श्रीसम्पत्सिंहासनप्रदः श्रीमद्मुक्कमहीपालराज्यपट्टाभिषेककृत् आचार्यकृतभाष्यादि ग्रन्थवृत्तिप्रकल्पकः सकलोपनिषद्भाष्यादीपिकादिप्रकाशकृत् सर्वशास्त्रार्थतत्त्वज्ञो मन्त्रशास्त्राब्धिमन्मन्दरः विद्वन्मणिशिरश्लाघ्य बहुग्रन्थविधायकः सारसत्त्वसमुद्धत सारासारविचक्षणः सौतस्मार्थसदाचार संस्थापनदुरन्धरः वेदशास्त्रबहिर्भूत दुर्मताम्भोधिशोषकः दुर्वादिगर्वदावाग्निः प्रतिपक्षे भकेसरी यशो जैवातृकद्योष्णा प्रकाशितदिगन्तरः अष्टाङ्गयोगनिष्णात साङ्ख्ययोगविशारदः राजाधिराजसन्दोहपूज्यमानपदाम्बुजः महावैभवसम्पन्न औदार्य श्रीनिवासभू तिर्यगानुन्दोलिकामुख्य समस्तविरुदाज्यकः महाभोगी महायोगी वैराग्यप्रथमाश्रयः श्रीमान् परमांसादि सद्गुरु करुणानिधिः तपप्रभावनिर्धूत दुर्वारकलिवैभवः निरन्तर शिवध्यान शोषिताखिलकल्पषः निर्जितारादिषड्वर्गो दारिद्र्योन्मूलनक्षमः जितेन्द्रिय सत्यवादी सत्यसन्धो दृढव्रतः शान्तात्मा सुचरित्राढ्य सर्वभूतहितोत्सुकः कृतकृत्यो धर्मशीलो दान्तो लोभविवर्जितः महाबुद्धिर्महावीर्यो महातेजा महामनाः तपोराशि ज्ञानराशि कल्याणगुणवरिधिः नीतिशास्त्रसमुद्धत्ता राज्यमौलिशिरोमणिः शुद्धसत्त्वमयो धीरो देशकालविभागवित् अतीन्द्रियज्ञाननिधिर्भूतभाव्यर्धकोविदः गुणत्रयविभागज्ञा सस्यासंज्ञाशास्त्रमधीक्षितः ज्ञानात्मकैकदण्डाढ्यः कौसुम्बवसनोज्ज्वलः रुद्राक्षमालिकाधारी पद्मोद्धूलितदेहवान् अक्षमालालसस्थलसद्दत्त त्रिपुणा त्रिपुण्ड्राङ्कितमस्तकः धरासुरतपःसम्पत्फलं शुभमहोदयः चन्द्रमूलीश्वर श्रीमत्पादपद्मार्चनोत्सुकः श्रीमच्छङ्करयोगीन्द्रचरणासक्तमानसः रत्नगर्भगणेशान प्रपूजनपरायण शारदाम्बादिव्यपीठ सपर्यास तत्पराचयः अव्याजकरुणामूर्तिः प्रज्ञानिर्जितगीष्पतिः उद्यानसत्कृतजगल्लोकानन्दविदायकः वाणीविलासभवनं ब्रह्माण्डं ब्रह्मानन्दैकलोलुपः निर्ममो निरहङ्कारो निरालस्यो निराकुलः निश्चिन्तो नित्यसन्तुष्टो नेतात्मा निरामयः गुरुभूमण्डलाचार्यो गुरुपीठप्रतिष्ठितः सर्वतन्त्रस्वतन्त्रश्च यन्त्रमन्त्रविचक्षणः शिष्टेष्टबलदाता च दुष्टनिग्रहदीक्षितः प्रतिज्ञातार्धनिर्वोढ निग्रहानुग्रहप्रभुः जगत्पूज्य सदानन्द साक्षात् शङ्कररूपभृत् महालक्ष्मी महामन्त्र पुरश्चर्यापरायणः विद्यारण्यमहायोगी नामस्तोत्तरं शतं यः पठेत् सततं संपत्सारस्वत निधिर्भवेत्
इति श्रीविद्यारण्यस्तोत्ररत्नामस्तोत्रं सम्पूर्णं। लोका समस्ता सुखिनो भवन्तु, लोका समस्ता सुखिनो भवन्तु, लोका समस्ता सुखिनो भवन्तु। ओम शांति शांति शांति। स्वस्ति। शुभं भूयात्।